ओम मुनित्रयं नमस्कृत्य दुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र तद्धितप्रकरणे रक्ताद्यर्थकप्रकरणं पठन्तः स्मः। रक्ताद्यर्थकप्रकरणस्यास्य द्वितीयः पाठः गतपाठः अस्माकं क्रमे प्रवृत्तः। अस्मिन् द्वितीये पाठे अस्माभिः नक्षत्रेण युक्तः कालः इत्यस्य सूत्रस्य उदाहरणानि दृष्टानि। पुष्येण युक्तम् अहः पौषं भवति। पुष्येण युक्ता रात्रिः पौषी भवति। नाम पुष्यनक्षत्रेण युक्तम् अहः पुष्यनक्षत्रेण युक्ता रात्रिः इत्यर्थः। क्रमशः पौषं पौषी इति च भवति। पुल्लिङ्गे यदि दिवसः इति विवक्ष्यते तर्हि पौषः दिवसः इति वा उच्यते इति पठित्वा ततः परम् अस्माभिः सूत्रं पठितं लुबविशेषे इति। नाम अविशेषे गम्यमाने लुप् भवति। लुप् अर्थात् लोपः भवति। कस्य? नक्षत्रेण युक्तः कालः इत्यस्य। तत्रोक्तं पूर्वेण विहितस्य लुप् स्यात् षष्टिदण्डात्मककालस्य अवान्तरविशेषश्चेन्न गम्यते इति। अर्थात् सामान्योक्तिः यदा उच्यते अद्य पुष्यः, एवं खलु, तदा नाम अस्मिन् निश्चिते काले एव पुष्यनक्षत्रम् अथवा अमुकं नक्षत्रं वर्तते इति एवं विशेषेण यदा न उच्यते तत्र घटिकात्मके काले, घटिकात्मके दिवसे, अहोरात्रे, रात्रौ वा दिवा वा कदा वा पुष्यनक्षत्रमस्ति इति अविशेषेण यदा उच्यते तदा तु नक्षत्रेण युक्तः कालः इत्यस्मिन् अर्थे विहितस्य प्रत्ययस्य लुप् भवति। अद्य पुष्यः इति च उदाहरणम् अस्माभिः तत्र दृष्टम्। तत्र च अद्य कृत्तिका, अद्य रोहिणी इत्यादीनि उदाहरणानि अपि वृत्तिकारेण यानि उक्तानि तानि अपि दृष्टानि। सम्यक्। एतावान् विचारः कृतः। ततः अस्माभिः श्रूयते यः प्रयोगः लोके प्रसिद्धः कः? पौर्णमासी पौषी अथवा एषा पौषी पौर्णमासी अस्ति इति। तर्हि पौर्णमास्यामपि तादृशः अविशेषः गम्यते एव इति कृत्वा तत्रापि अणो लुप् कुतः न स्यात्? कथं पुष्ययुक्ता पौर्णमासी पौषी इत्युच्यते इति तत्र पूर्वपक्षिणा उच्यते, भोः प्रत्ययस्य अत्रापि लुक् कुतो न लुबविशेषे इत्यनेन, यतः अत्रापि अविशेषः गम्यमानः अस्ति एव। किं सर्वस्यामपि पौर्णमास्यां पुष्यनक्षत्रं भवति वा? अथवा समग्रापि पौर्णमासी पुष्यनक्षत्रकालावच्छिन्ना भवति वा? न खलु। पौर्णमास्यां कस्मिंश्चित् काले दिवा वा रात्रौ वा अथवा यदा कदापि वा पुष्यनक्षत्रयुक्तः कालः भवति। समग्रा अपि पौर्णमासी पुष्यनक्षत्रयुक्ता तु न भवति।
अतः अविशेषेण वक्तव्ये सति नक्षत्रेण युक्तः कालः इति वक्तव्ये सति तत्र पुष्या पौर्णमासी इत्येव वक्तव्यं। पौषी पूर्णमासी कथम् इति तत्र जिज्ञासाम् उद्भाव्य तस्य समाधानम् अस्माभिः कृतं। यत् विभाषा फाल्गुनी श्रवणा कार्तिकी चैत्रीभ्यः इति निर्देशेन पौर्णमास्याम् अयं लुप् न इति ज्ञापितत्वात्, नाम सूत्रकारः स्वयं तत्र ज्ञापयति। तेन स्वयम् एतादृशाः प्रयोगाः कृताः वर्तते। तत्र फाल्गुनिः किञ्चन नक्षत्रम् एवं खलु, फाल्गुनिना युक्तः कालः, फाल्गुनी युक्ता पौर्णमासी, फाल्गुनी पौर्णमासी, कृत्तिका युक्ता पौर्णमासी, कार्तिकी मासी, चित्रा युक्ता पौर्णमासी, चैत्री पौर्णमासी इत्येवं रीत्या सूत्रकारस्य व्यवहारं दृष्ट्वा ज्ञायते। तेन स्वयमपि अविशेषे सत्यपि स्वस्य एव लुबविशेषे इत्यस्य प्रवृत्तिः एषु प्रयोगेषु न कृता वर्तते। अतः अनया सूत्रकारस्य प्रवृत्त्या ज्ञायते यत् पुष्ययुक्ता पौर्णमासी पौषी भवितुम् अर्हति। तत्रापि नक्षत्रेण युक्तः कालः इति अविशेषे गम्यमाने अपि लुपं न प्राप्नोति, अर्थात् लोपं न प्राप्नोति। तत्र सः अणतिष्ठत्येव, अण्णन्तत्वात् ङीपपि भवत्येव पौषी इति रूपं तत्र सिद्ध्यति। समीचीनम्। पौषी इति प्रयोगः साधितः, परन्तु तत्र पुनः पूर्वपक्षिणा शङ्का कृता। भोः, यदि एषः सिद्धान्तः भवद्भिः सूत्रकारस्य ज्ञापनेन आविष्क्रियते यत् अमुकनक्षत्रेण युक्ता पौर्णमासी यदि वक्तव्या तर्हि तन्नक्षत्रवाचकात् शब्दात् अणः प्रत्ययस्य लुक् न भवति लुबविशेषे सत्यपि, अविशेषे सत्यपि लुप् न भवति, तर्हि कथं सः श्रवणा इति प्रयोगं करोति? श्रवणा पौर्णमासी स्वयं सूत्रे च पठति साक्षात् श्रवणा, तत्रापि श्रावणी इति वदेत्, श्रवणशब्दात् अणिसति, लुबविशेषे इत्यस्य तत्र अप्रवृत्तिं ज्ञापयित्वा अथवा प्रकटय्य तत्रापि सः श्रवणा इति न श्रावणी इति कथयेत्। एवं किल? तर्हि तेन एतादृशः मध्ये एकस्मिन् शब्दविषये एतादृशः भेदः व्यवहारः वा कुतः कृतः? यदि सर्वेपि शब्दाः अत्र नाम अविशेषे सत्यपि लुब्रहिताः प्रयुक्ताः अभविष्यन्, नाम अत्र लुप् न जातः अभविष्यत्, तर्हि अत्र ज्ञापकत्वं स्वीकर्तुं शक्यते स्म। परन्तु अत्र सर्वेषु शब्देषु तु सा व्यवस्था न दृश्यते। अत्र एकः शब्दः यः वर्तते सः शब्दः तत्र तु लुप् दृश्यते, श्रवण, तत्र श्रवणनक्षत्रं श्रवणयुक्ता पौर्णमासी श्रवणा इति व्यवहृतं। तेन स्पष्टतया ज्ञायते अत्र नक्षत्रेण युक्तः कालः इत्यस्मिन् अर्थे यः अणप्रत्ययः तस्य सूत्रकारेण लुप् कृतः। अतः भवद्भिः या युक्तिः पौषी पौर्णमासी इति उदाहरणस्य साधनाय अत्र प्रदर्श्यमाना वर्तते, सा युक्तिः मया तदा अङ्गीक्रियेत यदि सर्वेष्वपि शब्देषु सा व्यवस्था सूत्रकारेण आचरिता स्यात्, परन्तु सर्वेषु शब्देषु न दृश्यते।
अलुप् सर्वेषु शब्देषु न दृश्यते। श्रवण इत्यत्र तु लुप् दृश्यते एव। अतः केषुचित् भवितुमर्हति, केषुचित् न भवितुमर्हति। तर्हि ये शब्दाः साक्षात् निर्दिष्टाः सूत्रकारेण, के फाल्गुनी, कार्तिकी, चैत्री, तेषु एव भवन्तः अलुपं चिन्तयन्तु। यस्मिन् शब्दे तेन अयं लुप् इष्टः आसीत्, सः शब्दः तेन निर्दिष्टः अत्र श्रवण। अवशिष्टाः ये अन्येपि पौषादयः शब्दाः, तेभ्यः विशेषोक्तेः अभावात् तत्र पुष्या इत्येव वक्तव्यम्। अर्थात् लुप् कर्तव्यः, लुप् न कर्तव्यः। आम्, सर्वानपि शब्दान् यदि अत्र सः अलुबन्तान् एव पठति स्म, नाम अण्णन्तान् एव पठति स्म, तर्हि अहम् अङ्गीकरोमि स्म भवतां ज्ञापकं। परन्तु पश्यन्तु, तस्य एव तेनैव एकस्मिन् शब्दे तादृशः व्यवहारः स्वयं कृतः यत् एकत्र सः तत्र अणं न पठति, तस्य लुपं करोति अविशेषे गम्यमाने। तर्हि तेन भवताम् इदं ज्ञापनं प्रबलं न भवति इति। तर्हि कथं वा एतत् ज्ञापकं मया अङ्गीकर्तुं शक्यते इति आक्षिप्यते। तर्हि तत्र एतावान् विषयः आक्षेपसहितः अस्माभिः गतपाठे पठितः। तस्य अस्मिन् पाठे अपि सूक्ष्मतया स्मरणस्य अपेक्षा आसीदेव, अतः पुनः विस्तारेण एकवारम् उक्तं। यतः तच्छ्रवणं विना इह अवगमनं कदाचित् कष्टकरं स्यात् अग्रे, नाम सिद्धान्तः यः वर्तते। अतः एतावान् विषयः पुनः पुनः चिन्तनं विधाय अस्माकं स्पष्टः अपेक्षितः भवति। समीचीनम्। ततः अग्रे वयं पठिष्यामः। गतपाठस्य अन्तिमा पङ्क्तिः व्याख्यायाः एवम् आसीत्। ननु तर्हि श्रवणयुक्तपौर्णमास्यां लुबभावात् कथं श्रवण इति निर्देशः इत्यत आह इति एतावान् विषयः गतपाठे चर्चितः। अधुना तावत् वयं तत्र इतः अग्रे पठिष्यामः। एवञ्च अयं तत्र रक्ताद्यर्थकप्रकरणस्य तृतीयस्य पाठस्य आरम्भः भवति। तृतीयः पाठः अस्माभिः अधुना अस्ति पठनीयः। सम्यक् भवतु। व्याख्याता अग्रे किं कथयति तद्द्रष्टव्यं। समग्रः अपि पक्षः, पूर्वपक्षः अस्माकं बुद्धौ अस्ति एव, सः बुद्धौ स्थापनीयः। आक्षेपः यः कृतः सः अस्माकं बुद्धौ अस्ति एव। ततः अग्रे अस्माभिः अत्र अस्ति विचारणीयम्। तत्रोच्यते तदाह इत्यत आह किमाह श्रवणशब्दात् त्वत एव लुबिति। तत्र उच्यते मूले यदुक्तं तद्द्रष्टव्यमस्ति। किमुक्तं? श्रवणशब्दात् तु अत एव लुपु इत्युक्तं। तत्र नाम श्रवणशब्दात् अतः एव नाम कुतः? सूत्रे पाठवशात्। सूत्रे पाठवशात् अतः एव श्रवणशब्दात् लुप् भवति इत्यर्थः। सम्यक्। अग्रे च कथयति युक्तवद्भावाभावश्च इति। युक्तवद्भावोऽपि न भवति।
कोऽयं युक्तवद्भावाभावः इत्यपि अनुपदमेव वक्ष्यते। कथयति आदौ अस्य अर्थम् इतोपि सरलीकृत्य पुरतः उपस्थापयति व्याख्याता। कथयति श्रवणा इति निपातनादेव पौर्णमास्यां लुबित्यर्थः। नाम श्रवणयुक्ता पौर्णमासी इत्यस्मिन् अर्थे लुब् भवति। कुतः? सूत्रे निपातनवशात्, सूत्रे निपातनं कृतम् अस्ति अतः। अपि च फल्गुनी कार्तिकी चैत्री इत्यादीनामपि निपातनम् एव अस्ति। कुतः? यतः लुबविशेषे इत्यनेन लुप् खलु प्राप्नोति स्म, तस्य अलुपः निपातनम्। अत्र च लुपः निपातनम् इति अवगन्तव्यं। निपातनं च किं भवति इति अस्माभिः असकृत्पूर्वं ज्ञातं पठितं वा वर्तते। सम्यक्। तत्र अत्रापि यदि लुप् विहितः तर्हि लुप् निपातनवशात् ज्ञातव्यः। अवशिष्टेषु 3 शब्देषु फाल्गुनी कार्तिकी चैत्री तत्र यदि लुप् न विहितः तर्हि निपातनादेव अलुबपि ज्ञेयः। सम्यक्। अग्रे कथयति। मूले यदुक्तं श्रवणशब्दात् तु अत एव लुपु इति एतावतः पङ्क्तेः भागस्य स्पष्टता जाता। अग्रे कथयति ननु कृत्तिकाश्रवणः पुष्यः चित्रास्वात्योर्यदन्तरम् इत्यादौ श्रवणशब्दस्य पुंलिङ्गत्वदर्शनेन तस्मात् अणः लुपि कृते लुपियुक्तवद्व्यक्तिवचने इति पुल्लिङ्गत्व अवश्यं भावात् श्रवणेति कथं स्त्रीलिङ्गता इत्युच्यते। एषा पङ्क्तिः अधुना अवगन्तव्या वर्तते। अत्र कश्चन पूर्वपक्षः अस्ति, तस्य समाधानम् उपरि अस्ति। क्व? युक्तवद्भावाभावश्च इत्यत्र समाधानम् अस्ति। यद्यपि उपरि यद्वाक्यम् उक्तं खलु मूले, किं श्रवणशब्दात् अत एव लुपु युक्तवद्भावाभावश्च एवं खलु इति यदुक्तं तत्र विषयद्वयं। नाम अत्र कथं लुप् भवति इति चेत् निपातनात् लुप् भवति, अत एव इत्युक्तम्। अपि च द्वितीयः विषयः युक्तवद्भावाभावोऽपि भवति अत्र इत्यपि उक्तम् अस्ति। तत्र इदानीं युक्तवद्भावस्य अभावः यदि अस्माभिः अवगन्तव्यः तर्हि तत्र अस्माभिः युक्तवद्भावः आदौ अवगन्तव्यः। अर्थात् किं पुनः वदामि, युक्तवद्भावस्य अभावः यदि अवगन्तव्यः तर्हि युक्तवद्भावः आदौ खलु अवगन्तव्यः। तदर्थम् अस्याः पङ्क्तेः, नाम अग्रे यः पक्षः उत्थापितः वर्तते ननु इत्यतः आरभ्य ततः अपि पूर्वम् अस्माभिः एकं सूत्रम् अत्र सामान्येन द्रष्टव्यं वर्तते, यच्च सूत्रं वयम् अग्रे पठिष्यामः। अत्रैव तद्धितेषु एव पठिष्यते, परन्तु अग्रे पठिष्यते। तस्य पठनम् अग्रे अस्ति, परन्तु अधुना प्रकृतविचारस्य अवगमनाय तस्य सूत्रस्य पठनम् अपेक्षितम् अस्ति। तत्सूत्रम् अष्टाध्याय्यां प्रथमाध्यायस्य द्वितीयपादस्य 51 सूत्रं भवति, अथवा 51तमं सूत्रं भवति। सूत्रं भवति लुपि युक्तवद्व्यक्तिवचने इति खलु। तेन सूत्रेण किमुच्यते इति चेत् लुपि युक्तवत् व्यक्तिवचने। पदच्छेदं पश्यन्तु। लुपि अर्थात् लुपि सति प्रकृतेपि लुप् जातः वर्तते। नाम लुपि इति लुप्तसंज्ञया
लुप्तस्य प्रत्ययस्य अर्थः उच्यते। तत्र लुपि युक्तवद्व्यक्तिवचने भवतः इति उच्यते इति तस्य अर्थः ग्रन्थेषु उक्तः वर्तते। कौमुद्याम् अर्थं वयं पठिष्यामः। लुपि सति प्रकृतिवल्लिङ्गवचने स्तः इति तस्य अर्थः। कौमुद्यां सरलतया स्पष्टतया अपि च लाघवेन उक्तं वर्तते। काशिकायामपि सरलतया उक्तं वर्तते, परन्तु कौमुद्याः सूत्रार्थे अवधानं कुर्वन्तु। कुत्र लुपियुक्तवद्व्यक्तिवचने किं कथितं? लुपि सति अर्थात् यदा लोपः भवति तदा लोपानन्तरं प्रकृतिवल्लिङ्गवचने स्तः, नाम या प्रकृतिः भवति, नाम यस्याः प्रकृतेः सः प्रत्ययः विहितः लुप्तः भवति। नाम यथा प्रकृते अस्माभिः नक्षत्रेण युक्तः कालः इत्यस्मिन् अर्थे प्रत्ययः खलु क्रियते, ततः अविशेषे सति तस्य लुप् क्रियते, तर्हि यत्र सः प्रत्ययः लुप्तः भवति तर्हि लुपि सति तत्र या प्रकृतिः भवति तस्याः प्रकृतेः यद्वचनं यच्च लिङ्गं भवति तदेव निष्पन्नायाः प्रकृतेः वचनं लिङ्गं च भवति इत्यर्थः। अयमेव युक्तवद्भावः इत्युच्यते। सम्यक्। इति तु सामान्येन अत्र अस्माभिः अस्य सूत्रस्य अयमर्थः दृष्टः। इदानीम् अग्रे एषा पङ्क्तिः पठनीया अस्ति। पश्यन्तु किं कथयति। ननु कृत्तिका श्रवणः पुष्यः चित्रा स्वात्योर्यदन्तरम् इति क्वचित् ग्रन्थे नक्षत्राणां विवरणसमये किञ्चन ज्योतिषस्य ग्रन्थः अयं स्यात् वा अथवा कश्चन आर्षज्योतिषस्य ग्रन्थो वा अथवा ग्रन्थान्तरमपि भवितुमर्हति, यस्मिन् ग्रन्थे नक्षत्राणां नाम्नां विवेचनं कृतम् अस्ति। सद्यः एषा पङ्क्तिः कुतः स्वीकृता, कस्मात् ग्रन्थात् स्वीकृता इति अहं न जानामि, न च मया ज्ञातुं तत्र अनुसन्धानं कृतं समयाभावात्। परन्तु अत्र अपेक्षितः अर्थः यः अस्माकं वर्तते तत्र तु स्पष्टता निश्चयेन भविष्यत्येव, तत्र संशयः नास्ति। नाम एवं रीत्या नक्षत्राणां परिगणनसमये क्वचित् अथवा नक्षत्रविषयिण्याः व्यवस्थायाः कथनसमये क्वचित् कृत्तिका श्रवणः पुष्यः चित्रा स्वात्योर्यदन्तरम् एवं रीत्या श्लोकस्य एषा पङ्क्तिः या श्रूयमाणा वर्तते इत्यादौ श्रवणशब्दस्य पुल्लिङ्गत्वदर्शनात् कदाचित् अमरकोशस्यपि एषा पङ्क्तिः भवितुमर्हति, न जानामि। भवन्तः श्रोतारः तत्र अनुसन्धानं करिष्यन्ति इति विश्वसिमि। भवतु। यथा अमरकोशः सर्वोऽपि मम बुद्धौ उपस्थितः नास्ति। तत्र काश्चन पङ्क्तयः उपस्थिताः सन्ति अपि, परन्तु सर्वाः न सन्ति। एषा सद्यः उपस्थिता नास्ति। भवतु नाम इत्यादौ नाम एतादृशेषु नाम इत्यादिषु वचनेषु अथवा श्लोकेषु श्रवणशब्दस्य पुल्लिङ्गत्वदर्शनेन, नाम श्रवणशब्दः अत्र पुल्लिङ्गे प्रयुक्तः वर्तते। पश्यन्तु मध्ये श्रवणः इति। तस्मात् अणः लुपि कृते, तस्मात् अणप्रत्ययः भवति नक्षत्रेण युक्तः कालः इत्यस्मिन् अर्थे। किं वक्तुं? श्रवणा पौर्णमासी इति वक्तुं लुपि कृते कथयति लुपियुक्तवद्व्यक्तिवचने इति। नाम तेन सूत्रेण यस्य च अर्थः अधुनैव अस्माभिः दृष्टः, पुल्लिङ्गत्व आवश्यं भावात्, नाम लुपियुक्तवद्व्यक्तिवचने किमुक्तं? नाम लुपि सति प्रकृतिवत् लिङ्गवचने स्तः इत्युक्तं खलु। अतः
श्रवण इति कथं स्त्रीलिङ्गता? तर्हि सूत्रे श्रवण इति कुतः दृश्यते? लुपि सति श्रवण इति व्यवहारः कर्तव्यः खलु। स्वयमेव पाणिनेः तत्र नियमः अस्ति लुपियुक्तवद् व्यक्तिवचने इति। तर्हि श्रवण इति स्त्रीलिङ्गनिर्देशः कुतः कृतः इति तत्र पूर्वपक्षिणः अन्यः कश्चन पूर्वपक्षः अत्र उपस्थितः जातः अस्ति। अत आह किमाह युक्तवद्भावाभावश्चेति मूले उक्तं पश्यन्तु। युक्तवद्भावाभावश्च निपातनादिति शेषः व्याख्याता कथयति। नाम लुपियुक्तवद्व्यक्तिवचने इत्यनेन सूत्रेण मूलप्रकृतेः श्रवण इत्यस्य यल्लिङ्गं तदेव लिङ्गं लुपि सति अपि प्राप्यमाणम् आसीत् यत् तादृश पुल्लिङ्गताप्राप्तेः बाधः अपि अत्र निपातनादेव अवगन्तव्यः। नाम लुपियुक्तवद्व्यक्तिवचने इत्यस्य प्रवृत्तिः अत्र नैव भवति। अतः कार्यद्वयमत्र निपातनवशात् अवगन्तव्यं। भोः श्रवणशब्दात् तु अतएव लुप् नाम लुप् तत्र भवति, अन्यत्र अलुप् अत्र निपातनादेव, परन्तु निपातने सति तेन अन्यत्रापि ज्ञाप्यमानम् अस्ति। अतः पौषी पौर्णमासी इत्यादीनि अपि सिद्ध्यन्ति, फाल्गुनी कार्तिकी चैत्री इत्यादयस्तु सिद्ध्यन्त्येव। पुनश्च श्रवण इत्यत्र निपातनवशादेव तत्र लुप् युक्तवद्भावस्य अभावश्च, अर्थात् लुप्तवद्भावाभावश्च अत्र निपातनवशादेव अस्माभिः अवगन्तव्यः इत्युच्यते। सम्यक्। अतः एव तत्र उक्तं किं नाम श्रवण इति रूपं सिद्ध्यति। सम्यक्। इदानीं पश्यन्तु, इतोपि अत्र विचारः अस्ति एकः। कथयति अग्रे व्याख्यातारं पश्यन्तु। ननु तर्हि श्रावणीति नैव स्यात्। तर्हि श्रावणी पौर्णमासी इति यः प्रसिद्धः व्यवहारः अस्ति लोके, सः तु प्रयोगः तर्हि असाधुः, सः तु न स्यादेव इत्येत् न, सोऽपि प्रयोगः भवति। भवन्तः तर्हि चिन्तयेयुः, किं भोः व्याकरणे यथा इच्छन्ति तथा भवति। न, तथा न, सर्वमपि युक्त्या साध्यते। एषा एव युक्तिः खलु, शास्त्रकाराणाम् एषा एव युक्तिः खलु। सर्वमपि अत्र युक्त्या साध्यते। तर्हि पश्यन्तु, इदानीं श्रावणी इत्यपि प्रयोगः भवति, नाम अलुपः पक्षे अपि लोपः भवति, नाम अण न लुप्यते इत्यपि पक्षः अस्ति, परन्तु सः पक्षः शास्त्रसम्मतः, नाम शास्त्रेण साध्यते। सर्वादौ तु लोके प्रयोगः श्रूयते, अतः तस्य अन्वाख्यानं व्याकरणेन क्रियते। अतः तत्र उच्यते तर्हि श्रावणी इति कथं, नाम तत् सः तु प्रयोगः न स्यादेव खलु, परन्तु अपेक्षितः सोऽपि प्रयोगः। श्रवणा पौर्णमासी इति तु अस्ति एव, परन्तु श्रावणी पौर्णमासी इत्यपि खलु भवेत्। तर्हि इत्यतः किमाह मूले उच्यते किम् अबाधकान्यपि निपातनानि इत्युच्यते। नाम निपातनानि यानि भवन्ति तानि निपातनानि अबाधकानि भवन्ति। व्याख्यायाम् अस्याः विवरणादपि पूर्वं मां शृण्वन्तु। अस्माभिः एतावता तत्र पौषी पौर्णमासी इति उदाहरणं पठितं। फाल्गुनी पौर्णमासी, कार्तिकी पौर्णमासी, चैत्री पौर्णमासी इति सर्वाणि उदाहरणानि दृष्टानि, निपातनवशात् इमानि साधितानि। अत्र निपातितानि, अतः पौषी इत्यादिषु अपि तत्र अलुप् निपात्यते इति दृष्टं। तद्वत् श्रवण इत्यत्र तु लुप् निपात्यते। उक्तं खलु श्रवणशब्दात् अत एव लुप्। तर्हि इदं निपातनम् अस्ति। याः व्यवस्थाः पृथक् साक्षात् पृथक् सूत्रेण न साध्यन्ते, परन्तु सूत्रकारस्य व्यवहारं दृष्ट्वा ताः याः व्यवस्थाः ज्ञापिताः भवन्ति स्वकीयेन व्यवहारेण,
तादृशाः व्यवस्थाः निपातनपदवाच्याः निपातनम् इत्युच्यन्ते। तर्हि प्रकृते अपि श्रवण इति शब्दविषये निपातनम् अस्ति। तर्हि तत्र उच्यते अबाधकान्येव निपातनानि, नाम निपातनानि यानि भवन्ति तानि अबाधकानि एव न अपि इति अस्ति। अबाधकान्यपि निपातनानि, नाम निपातनानि अबाधकानि अपि भवन्ति इत्यर्थः। नाम बाधकानि न भवन्ति इति न, बाधकानि तु भवन्त्येव, अबाधकानि अपि भवन्ति। अर्थात् पक्षद्वयमस्ति तत्र। अबाधकानि निपातनानि इत्यपि अस्ति, नैव बाधकानि निपातनानि इति वस्तुतः भाष्ये पठितमस्ति। अबाधकान्यपि निपातनानि इत्यपि वर्तते। यथा श्रवणशब्दात् तत्र पौषी फाल्गुनी चैत्री इत्यादिवत् अणः अलुप् प्राप्तः इति ज्ञापनेन, परन्तु तस्य अलुपः बाधः श्रवण इति निपातनेन कृतः। अलुपः बाधो नाम लुपः विधानम् इत्यर्थः। श्रवण इत्यनेन कृतः तस्य बाधः, निपातनेन बाधः कृतः, कस्य अलुपः, अर्थात् लुप् जातः इत्यर्थः। तर्हि इदं निपातनं किं निपातनं? श्रवण। इदं निपातनं बाधकं सम्पन्नं, कस्य? अलुपः। यश्च अलुप् पौषी इत्यत्र जातः वर्तते, फाल्गुनी इत्यत्र जातः वर्तते, कार्तिकी चैत्री इत्यत्र च जातः वर्तते। अतः तस्य अलुपः बाधः अत्र श्रवण इति निपातनेन कृतः। सम्यक्। अतः उच्यते बाधनानि निपातनानि। परन्तु अयमपि सिद्धान्तः अस्ति, कः? अबाधकान्यपि निपातनानि अबाधकानि अपि भवन्ति, प्रयोगं दृष्ट्वा। अर्थात् श्रवण इत्यनेन निपातनेन अत्र अतीव अवधानेन श्रोतव्यं। श्रवण इति निपातनेन प्रकृते अलुपः बाधः लुप् रूपेण खलु कृतः। अतः बाधकम् इदं निपातनं सञ्जातं। किं निपातनं? श्रवण इति। तदेव सर्वात्मना बाधकमेव भवति इति नास्ति, अबाधकमपि भवति। नाम क्वचित् श्रवणशब्दात् तस्य अणः अलुप् अपि भवति, लुबेव भवति इति न। अतः अलुपि सति सः अलुप् अर्थात् न लुप्, अर्थात् सः अण तत्र तिष्ठति। अतः श्रवण अण, श्रावण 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 ङीप्, श्रावण इ, श्रावण इ, श्रावणी, सुहल्ङ्यादिनलोपः श्रावणी इत्यपि सिद्ध्यति इत्यर्थः। अतः अबाधकान्यपि निपातनानि इति न्यायमाश्रित्य पक्षे श्रावणी इत्यपि प्रयोगो भवति इति ज्ञातं। तर्हि पश्यन्तु, श्रवण इत्यपि साधितं, श्रावणी इत्यपि साधितं, पौषी इत्यपि साधितं। तादृशाः अस्माकं ऋषयः यैः शब्दानाम् अन्वाख्यानाय तत्र अनेका व्यवस्था कल्पिता वर्तते, अनेकविधरीत्या शब्दानाम् अन्वाख्यानं कृतं वर्तते। परन्तु आनन्दः तदा एव प्राप्तुं शक्यते यदि एताः व्यवस्थाः अवगताः भवन्ति तर्हि। सम्यक्। इदानीं व्याख्यातारम् अनुसरन्तु, किं कथयन्ति। अत आह अबाधकान्यपि निपातनानि कथ्यते अग्रे। इयं परिभाषा वृत्तौ स्थिता। वृत्तिर्नाम काशिकाग्रन्थः। काशिकाग्रन्थे एषा परिभाषा पठ्यते। अग्रे कथयति सर्वाद् सूत्रभाष्ये तु सर्वादीनि सर्वनामानि बाधकान्येव निपातनानि इत्युक्तम्। नाम भाष्यकारेण तु अबाधकान्यपि निपातनानि इति नोक्तं, बाधकान्येव निपातनानि इत्युच्यते। परन्तु काशिकाकारेण अबाधकान्यपि निपातनानि इत्यपि स्वीकृतं वर्तते श्रावणी इत्यादीनां प्रयोगाणां साधनाय।
तत्र नागेशादयः अग्रे अभिप्रायं प्रकटयन्ति। नाम यदि यदि भाष्यकारेण बाधकान्येव निपातनानि इत्युच्यते तर्हि तत्र कथं वा श्रावणी इत्यस्य प्रयोगस्य सिद्धिः स्यात्। अबाधकान्यपि निपातनानि इति यदि पक्षः स्वीकृतः स्यात् तदैव खलु श्रावणी इत्यपि प्रयोगः सेत्स्यति, यथा अस्माभिः साधितः सः प्रयोगः, वा न वा? कथं तर्हि प्रयोगनिर्वाहः इति चेत् तत्र उच्यते यत् बाधकान्येव निपातनानि इति बाधकानि निपातनानि इत्यस्य न्यायस्य अनित्यत्वं भाष्यकारेण स्वीक्रियते। एवं खलु? नाम भाष्यसिद्धान्तानुसारं तत्र उक्तज्ञापकं यद् वर्तते, न परिभाषायाः तु अनित्यत्वं भवतु नाम सः एकः पक्षः। ज्ञापिकाः परिभाषाः याः भवन्ति ताः सर्वाः अपि अनित्याः भवन्ति, नित्यतया न प्रवर्तन्ते। परन्तु प्रकृते यद् ज्ञापकं स्वीक्रियमाणमस्ति खलु अस्माभिः, तस्य ज्ञापकस्य एव भाष्यकारेण अनित्यता उक्ता वर्तते। नाम लक्ष्यं दृष्ट्वा प्रवर्तते, लक्ष्यं दृष्ट्वा न प्रवर्तते इति। अतः भाष्यस्य एतादृशं सिद्धान्तं वीक्ष्यैव तत्र ज्ञापकानाम् एतेषां नित्यत्वम् अनित्यत्वं च प्रतिपाद्य तत्र पौषी श्रावणी इत्यादयः प्रयोगाः अस्माभिः साधनीयाः। अतः भाष्ये तु उक्तं बाधकान्येव निपातनानि इति भाष्ये तु उक्तम्। अतः तस्य विरुद्धं कथनम् अबाधकान्यपि निपातनानि इति न कर्तव्यम् इति नव्याः तथा अपि अभिप्रयन्ति। स च विषयः उद्ग्रन्थस्थः भवति। सद्यः काशिकामतं पुरस्कृत्य दीक्षितेन मूलग्रन्थे यदुक्तं वर्तते, एतावता तु दीक्षितं दृष्ट्वा एवं भाति, अत्रत्यं कौमुद्याः मूलं दृष्ट्वा एवं भाति यत् तत्र दीक्षितेन काशिकाकारस्य अबाधकान्यपि निपातनानि इति मतं स्वीकृतमस्ति। विस्तरस्तु तत्र प्रौढमनोरमाग्रन्थे द्रष्टव्यः। कदाचित् तत्र अयं विषयः खण्डितः स्यादपि, परन्तु सद्यः कौमुदीं दृष्ट्वा तु अस्य खण्डनं न स्वीकारः एव भासते। अतः एव श्रावणी इति कथयति। यदि ज्ञापकस्य एव अनित्यत्वं स्यात् तर्हि अत्रैव कथयति स्म साक्षादेव। अतः सद्यः कौमुदीं दृष्ट्वा भासते यत् दीक्षितेन काशिकायाम् अबाधकान्यपि निपातनानि इति न्यायः आदृतः वर्तते, स्वीकृतः वर्तते इत्यर्थः। सम्यक् इति एतावान् विशेषः एतत् सूत्रगतः भवति। तर्हि महान् एव विशेषः अत्र वस्तुतः अस्माभिः पठितः। लुबविशेषे इत्यत्र एतद्व्याजेन विशिष्टाः प्रयोगाः अस्माभिः अत्र साधिताः, तन्न विस्मर्तव्यम्। समीचीनम्। तदधुना वयम् अग्रिमं सूत्रं पठिष्यामः। तत्र लुपः एव प्रसङ्गे अग्रिममपि सूत्रं पठ्यते। सूत्रं वर्तते इत्थम् अग्रिमम्। संज्ञायां श्रवणाश्वत्थाभ्याम् इति। तत्र संज्ञायाम् इति सप्तमी विभक्तेः एकवचनम् अस्ति। श्रवणाश्वत्थाभ्याम् इति पञ्चमी विभक्तेः द्विवचनम् अस्ति। श्रवणश्च अश्वत्थश्च श्रवणाश्वत्थौ ताभ्यां श्रवणाश्वत्थाभ्याम् एवं च
प्रकृते लुबविशेषे इत्यस्मात् सूत्रात् लुप् इति पदं तेन रक्तन्रागात् इत्यस्मात् तेन नक्षत्रेण युक्तः कालः इति समग्रमपि सूत्रं तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च इति एतत् सर्वमपि अनुवृत्त्या लभ्यते। समीचीनं। ततः तत्र सूत्रार्थः कर्तव्यः अस्ति। तदर्थं व्याख्या प्रवेष्टव्या उच्यते। श्रवणाश्वत्थाभ्यां परस्य नाम सूत्रार्थमेव कथयन्नस्ति साक्षात्। श्रवणाश्वत्थाभ्यां परस्य नाम श्रवण इत्यस्मात् अश्वत्थ इत्यस्माच्च परस्य अग्रे उच्यते नक्षत्रप्रत्ययस्य नक्षत्रवाचकः यः शब्दः तत्र नक्षत्रार्थे यः प्रत्ययः न नक्षत्रेण युक्तः कालः इत्यस्मिन् अर्थे यः विहितः प्रत्ययः नक्षत्रप्रत्ययः इत्यस्य कः अर्थः नक्षत्रेण युक्तः कालः इत्यस्मिन् अर्थे विहितः यः प्रत्ययः तस्य लुप् स्यात्। तस्य लुप् भवति कदा संज्ञायां गम्यमानायां संज्ञा यदि गम्यमाना अस्ति तर्हि नान्यथा। समीचीनम्। अग्रे कथयति ननु लुबविशेषे इत्येव सिद्धे किमर्थम् इदं सूत्रम् इत्यत आह। एवं खलु लुबविशेषे इति किं कथयति नक्षत्रेण युक्तः कालः इत्यनेन विहितस्य लुप् स्यात् षष्टिदण्डात्मककालस्य अवान्तरविशेषश्चेन्न गम्यते इति खलु उच्यते। तर्हि तत्र संज्ञा वा भवतु असंज्ञा वा भवतु एतादृश अविशेषे गम्यमाने लुबविशेषे इत्यनेन एव तत्र लुप् भवितुम् अर्हति खलु। लुप् भवितुम् अर्हत्येव यदि तर्हि किमर्थम् इदं सूत्रम् इत्यत आह। अतः कथयति किं कथयति विशेषार्थोऽयमारम्भ इति नाम अयम् आरम्भः विशेषार्थः वर्तते इति। कः च सः विशेषः नाम यः विशेषः अस्माभिः नक्षत्रेण युक्तः कालः इत्यत्र पठितः। नाम यदा वयं निश्चित्य कथयामः आम् अस्मिन् अहनि पौषनक्षत्रम् अस्ति अथवा अस्यां रात्रौ क्षन्तव्यः अस्मिन् अहनि पुष्यनक्षत्रम् अस्ति अथवा अस्यां रात्रौ पुष्यनक्षत्रम् अस्ति अतः एषा रात्रि पौषी अस्ति अथवा एषा इदम् अहः पौषम् अहः वर्तते। एतादृशः विशेषः यदा उच्यमानः भवति यदा तादृशः विशेषः न भवति अनिश्चितिः भवति रात्रौ वा दिवा वा नक्षत्रं तदा तु लुप् भवति इति खलु उच्यते। तर्हि तत्र उक्तं लुप् अपेक्षितः परन्तु अविशेषेण विशेषे लुप् अपेक्षितः काभ्यां श्रवणाश्वत्थाभ्यां। सम्यक् एवं किल। अतः तत्र उच्यते उदाह्रियते श्रवणारात्रिरिति कथयति श्रवणयुक्तश्चन्द्रमसा युक्ता रात्रिः इत्यर्थः अथवा श्रवणनक्षत्रेण युक्ता रात्रिः इति वा अर्थः। सम्यक्। तर्हि तत्र श्रवणशब्दात् नक्षत्रेण युक्तः कालः इत्यनेन तत्र अणप्रत्ययः भवति। लुबविशेषे इत्यनेन तस्य लुप् प्राप्तः भवति
परन्तु पुनः संज्ञायां श्रवणाश्वत्थाभ्याम् इत्यनेन सूत्रेण संज्ञायां गम्यमानायां विशेषे च सति तत्र अणः लुप् भवति। सम्यक्। यद्यपि लुबविशेषे इत्यनेन वक्तुं शक्यते स्म, परन्तु अतः एव तत्र ज्ञायते, तेनैव सिद्धे अत्र किं विशेषार्थः अपेक्षितः अस्ति। अतः लुबविशेषे इत्यनेन अत्र लुपं वक्तुं न शक्नुमः। एतेन एव सूत्रेण संज्ञायां श्रवणाश्वत्थाभ्याम् इत्यनेन विशेषे सत्यपि लुबर्थम् अत्र इदं वचनं कर्तव्यम् इत्यर्थः। सम्यक्। अतः तत्र उक्तं श्रवणयुक्तः तदेव श्रवणयुक्तचन्द्रमसा युक्ता रात्रिः इत्यर्थः। तत्र विशेषः अस्ति। यथा पौषी रात्रिः, तद्वत् श्रावणी रात्रिः न भवति, श्रवणा रात्रिः, तत्र विशेषोऽपि अस्ति च। सम्यक्। अग्रे कथयति विभाषा फाल्गुनी श्रवणा इति सूत्रं ज्ञापकत्वेन पठितं खलु उपरि। विभाषा फाल्गुनी श्रवणा कार्तिकी चैत्रीभ्यः इति कथयति। इति सूत्रे श्रवणा इति निर्देशस्य सामान्यापेक्षत्वात् अपौर्णमास्यामपि युक्तवद्भावो नेति विज्ञायते। नाम तत्र निर्देशः कृतः श्रवणा, नाम तत्र युक्तवद्भावः नास्ति। अतः तेन युक्तवद्भावाभावेन यः श्रवणः इत्यत्र निपातितः कथयति विभाषाफल इति सूत्रे श्रवणः इति निर्देशस्य सामान्यापेक्षत्वात्, नाम सामान्येन अपेक्षितः सः निर्देशः वर्तते, नाम सर्वत्र प्रवर्तते इत्यर्थः। कथयति अपौर्णमास्यामपि, नाम पौर्णमासीं वक्तुं तु प्रवर्तते एव, अपौर्णमास्यां गम्यमानायामपि प्रवर्तते। अतः प्रकृते श्रवणारात्रि इत्यत्रापि लुपियुक्तवद्व्यक्तिवचने इत्यनेन श्रवणशब्दस्य यल्लिङ्गं प्राप्यमाणम् आसीत्, अन्यथा श्रवणः रात्रिः इति भवति स्म। तस्य पुल्लिङ्गत्वस्य युक्तवद्भावः विभाषा फाल्गुनी श्रवणा इत्यत्र सूत्रे श्रवणा इति निपातनेन एव निपात्यते। अर्थात् युक्तवद्भावस्य अभावः अत्र निपात्यते। सः युक्तवद्भावः अत्र न भवति। तेन श्रवण इत्यस्य या प्रकृतिः तस्य यल्लिङ्गं तल्लिङ्गं प्रकृते श्रवणशब्दस्य न भवति। ततः श्रवणः रात्रिः इति अनिष्टः प्रयोगः नैव लप्स्यते, अपि तु श्रवणारात्रिः इत्येव प्रयोगः लप्स्यते इत्यर्थः। तदेव कथयति अग्रे। अतः श्रवणारात्रिः इति सिद्धम् इति प्रकृतसूत्रे भाष्ये स्पष्टम् इति वयं न कथयामः इति तत्र भाष्यकारेण एव स्वयं तत्र उच्यते इत्यर्थः। एवं खलु। नाम तज्ज्ञापकं तस्य ज्ञापकस्य सामान्यापेक्षत्वात् अत्रापि प्रवर्तना भवति इत्यर्थः इति तत्र उच्यते। अतः एवमेवं रीत्या ज्ञापकानि कार्यं कुर्वन्ति इति अपि अस्माभिः तत्र बुद्धौ स्थापनीयम्। सम्यक्। इति प्रथमस्य उदाहरणस्य विशेषः श्रवणारात्रिः इति। संज्ञा च गम्यमाना वर्तते। तत्र कालगणनायां काचित् रात्रिः अथवा कश्चन रात्रिविशेषः तादृशः वर्तते यस्य नाम श्रवणा इति, अर्थात् यस्याः रात्रेः नाम श्रवणा इति भवति इत्यर्थः। सम्यक्। अग्रे कथयति उदाहरणान्तरं यच्छति अश्वत्थो मुहूर्तः इति। अश्वत्थः इति उदाहरणं साधनीयम्। उच्यते अश्वत्थो नाम अश्विनीनक्षत्रम्, अश्विनीनक्षत्रस्य नामान्तरं किम् अश्वत्थः इत्यपि।
अश्विनी भरणी कृतिका रोहिणी एवं किल उच्यते। तर्हि अश्वत्थ इत्यपि तस्य नामान्तरम् अश्वत्थः इति। एकः वृक्षविशेषोऽपि भवति, एकः नक्षत्रविशेषोऽपि भवति, अश्वत्थः एवं रीत्या उदाह्रियते। कथयति तेन युक्तः अश्वत्थः अश्वत्थो मुहूर्तविशेषः ज्यौतिषे प्रसिद्धः। ज्योतिषग्रन्थेषु अयं मुहूर्तः अथवा मुहूर्तः नाम कालविशेषः इत्यर्थः। नक्षत्रानुसारमेव ते कालाः परिगण्यन्ते। अतः नाम तदेव अश्विनी नक्षत्रं यस्मिन् मुहूर्ते अर्थात् काले भवति सः कालः अश्वत्थकालः इत्युच्यते अथवा अश्वत्थमुहूर्तः इत्युच्यते। सम्यक्। अतः तदुच्यते तेन युक्तः अश्वत्थः मुहूर्तविशेषः ज्यौतिषे प्रसिद्धः। नाम ज्योतिषे विद्यायां, ज्योतिषविद्या का? गणितविद्या, कालविद्या, ग्रहविद्या, खगोलविद्या, तस्यां विद्यायाम् अयं विषयः प्रसिद्धो वर्तते इत्यर्थः। समीचीनम्। अतः एवं रीत्या तत्र अस्माभिः भवति ज्ञातव्यम्। तर्हि किम्? अश्वत्थेन नक्षत्रेण युक्तः कालः, युक्तः मुहूर्तः, तस्य मुहूर्तस्य संज्ञा अस्ति, नाम अस्ति। तर्हि अश्वत्थशब्दात् अण आगच्छति। तत्र विशेषे गम्यमाने अपि लुब् अपेक्षितः, यश्च लुबविशेषे इत्यनेन न प्राप्तः, अतः तत्र संज्ञायां श्रवणाश्वत्थाभ्याम् इत्यनेन सूत्रेण तत्र अणः लुप् क्रियते। अतः अश्वत्थः मुहूर्तः, अयं मुहूर्तः अर्थात् कालविशेषः यस्मिन् अश्वत्थनक्षत्रम् अर्थात् नक्षत्रस्य उपस्थितिः भवति, सः कालविशेषः, सः मुहूर्तविशेषः अथवा सः मुहूर्तः अश्वत्थः इत्युच्यते। समीचीनम्। इति कश्चन विशेषः अत्र अस्ति। सम्यक्। अग्रे प्रत्युदाहरणानि कानिचन सन्ति, व्याख्याता तानि न कथयन्नस्ति, वयं विचारयामः। पृच्छति मूले संज्ञायां किं श्रावणी आश्वत्थी, नाम यत्र संज्ञा गम्यमाना नास्ति तत्र किं? तत्र सामान्येन अण्प्रत्ययः भवति। अण्णन्तत्वात् तत्र यथा अस्माभिः पौषीरात्रिः इति प्रयोगः साधितः खलु, नक्षत्रेण युक्तः कालः इत्यत्र, तद्वत् श्रावणीरात्रिः नाम यस्यां श्रवणनक्षत्रं भवति, अथवा आश्वत्थीरात्रिः यस्याम् अश्वत्थनक्षत्रकालः भवति इत्यर्थः। अत्र संज्ञा गम्यमाना नास्ति। श्रवणा इति तु काचित् रात्रिः वर्तते, तस्याः एव नाम इति प्रसिद्धं च। कश्चन मुहूर्तः वर्तते, तस्यः एव अश्वत्थः इति नाम प्रसिद्धश्च। अतः यत्र संज्ञा न गम्यमाना भवति तत्र एषा व्यवस्था न भवति इत्यर्थः। सम्यक्। इति तत्र उच्यते। ततः तत्र एतावान् विशेषः अस्य सूत्रस्य समाप्तः। इदानीं वयं सूत्रान्तरं प्रविशामः। अग्रिमं सूत्रं भवति द्वन्द्वार्थः इति। साक्षात् अग्रिममेव सूत्रं वर्तते, अष्टाध्याय्यामपि द्वन्द्वात् इति पञ्चमी विभक्तेः एकवचनं भवति। छः इति प्रथमाविभक्तेः एकवचनं भवति। सम्यक्। तत्र द्वन्द्वात् इत्यत्र यः द्वन्द्व इति शब्दः श्रूयते किल, तस्य विषये वयं जानीमः। कथं? समासाः पठिताः सन्ति, अतः चार्थे द्वन्द्वः,
नाम चार्थेषु द्वन्द्वः भवति इति। समुच्चयः, अन्वाचयः, इतरेतरयोगः, समाहारश्च इति चत्वारश्चार्थाः अस्माभिः विस्तरेण पठिताः वर्तन्ते। द्वन्द्वसमासश्च अस्माकं सूक्ष्मतया परिचितः वर्तते, वयं जानीमः। स एव द्वन्द्वः अत्रापि विवक्षितः भवतु। प्रकृतसूत्रं प्रति तेन रक्तं रागात्, ततः तेन नक्षत्रेण युक्तः कालः इत्यतः नक्षत्रेण युक्तः कालः समग्रमपि सूत्रम् अत्र लभ्यते। आम्, नक्षत्रेण इति यदा तृतीयान्तम् अस्ति एव, तर्हि तेन इत्यस्य अपेक्षा नापि स्यात् इति मम भाति। भवतु। अस्तु, तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च एतत् सर्वमपि अत्र अनुवर्तते। समीचीनम्। ततः कः सूत्रार्थः तत् खलु द्रष्टव्यम्। तदर्थं व्याख्याता आदौ द्रष्टव्यः। द्वन्द्वाच्चः अग्रे किम् अच्छा, साक्षात् उदाहरणं दत्तवान् एषः। आम्, मूले अस्ति सूत्रार्थः अस्ति, अत एव व्याख्यात्रा सूत्रार्थो नोक्तः, परन्तु अस्माभिः द्रष्टव्यः। किं कथयति तत् पश्यन्तु। नक्षत्रद्वन्द्वात्, एवं खलु। नाम तादृशं द्वन्द्वं वयं स्वीकुर्याम यस्य द्वन्द्वस्य निर्माणं नक्षत्रवाचकाभ्यां शब्दाभ्यां जातं भवति। सम्यक्। एवञ्च तर्हि तत्र नक्षत्रद्वन्द्वात् युक्ते काले, द्वन्द्वसमासस्थं पदम् अपेक्षितं, परन्तु नक्षत्रवाचकैः शब्दैः एव सः द्वन्द्वः निष्पन्नः स्यात्। तादृशनक्षत्रद्वन्द्वात् युक्ते काले, नक्षत्रद्वयेन यः कालः युक्तः भवति, तादृशः कालः यदा विवक्षितः भवति, तादृशयुक्ते काले छः स्यात्। छप् प्रत्ययः भवति। अविशेषे सत्यसति च, अर्थात् अविशेषे क्षन्तव्यः स्यात्, विशेषे सति असति च, अर्थात् विशेषः गम्यमानः स्यात् अथवा अविशेषो वा। विशेषे सति वा विशेषे असति वा, तत्र नक्षत्रद्वन्द्ववाचकात् युक्ते काले छप् प्रत्ययः कर्तव्यः इति अत्र इदानीम् अणः अपवादः पठ्यमानः वर्तते। सम्यक्। एतावता तु अस्माभिः नक्षत्रेण युक्तः कालः इत्यस्मिन् अर्थे अणेव पठितः, एवं खलु। पूर्वं तु भिन्नार्थे तेन रक्तं रागात् इत्यस्मिन् अर्थे ठक् पठितः, अणपि पठितः, परन्तु ठकः अपवादः अण पठितः। इदानीं नक्षत्रेण युक्तः कालः इत्यत्र अणः अपवादः ठक् पठ्यमानः, क्षन्तव्यः छफ् पठ्यमानः वर्तते। छ प्रत्ययं पठिष्यामः इत्यर्थः। सम्यक् इति सूत्रार्थः। उदाहरणं साधनीयं। किमस्ति? तिष्य पुनर्वसवीयम् अहः। नाम इदम् अहः यत् वर्तते, अहः नाम दिनम्, अहः अह्नि अह्नानि, एवं रीत्या नपुंसकलिङ्गे क्रियापदमिदं भवति इति वयं जानीमः। तर्हि किमुच्यते? तिष्यश्च पुनर्वसू च। व्याख्यातारं पश्यन्तु। तिष्यश्च पुनर्वसू च, तिष्य पुनर्वसू, ताभ्यां युक्तम् अहः, ताभ्यां युक्तं सत्यं, ताभ्यां युक्तम् अहः, तत्र तिष्य पुनर्वसवीयम् इति भवति इत्यर्थः, एवं खलु। अतः एवं रीत्या उदाहरणं, तिष्य पुनर्वसु इति भवति तत्र शब्दः, प्रातिपदिकं किं भवति? तिष्य पुनर्वसु इति।
तत्र छ प्रत्ययः एतेन सूत्रेण विधीयते। तिष्य पुनर्वसु द्वन्द्वे विद्यमानस्य पदस्य उकारान्तता वर्तते। तिष्य पुनर्वसु छ तस्य ईयस्थान ईयादेशः तिष्य पुनर्वसु ईय और गुणः इत्यनेन गुणः अर्थात् सु इत्यत्र विद्यमानस्य उकारस्य स्थाने गुणः। तिष्य पुनर्वसो ईय अवादेशः तिष्य पुनर्वसव ईय तिष्य पुनर्वसवीय। रात्रिः खलु अतः अदन्तत्वात् टाप् भवति। तिष्य नैव अहः खलु दिनं खलु अतः सुप्रत्ययः तस्य स्थाने अम् पूर्वरूपम् अतः तिष्य पुनर्वसवीयम् अहः इति उदाहरणं सिद्ध्यति। सम्यक्। एतावान् विशेषः अस्मिन् उदाहरणे अस्माभिः दृष्टः। उदाहरणान्तरं श्वः साधयिष्यामः। एतं संस्मृत्य अद्यतनपाठे तावत् अत्र एतावानेव विषयः उपसंह्रियते। मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। एवञ्च रक्ताद्यर्थकप्रकरणस्यास्य अयं तृतीयः पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः।